भगवतः सोमस्य परितः शक्तीनां पूजनं विधाय आप्यायिनी राका कुमुदवती नंदा सुधा संजीवनी क्षमा आप्यायिनी चंद्रिका हलादिनी इत्यादीनां नवशक्तीनां पूजनं कृत्वा दलेषु नवदलेषु अष्टेशरेषु शक्तीनाम् अर्चनं कुर्यात्। रोहिणी कृतिका रेवती भरणी रात्रिः आर्द्रा ज्योत्स्ना कला एतासां नवशक्तीनां परितः केसरेषु दलेषु उपरि राका कुमुदवती इत्यादीनां केसरेषु रोहिणी इत्यादीनाम् अर्चनां कुर्यात्। दलाग्रेषु गृहानष्टो दिशानाथानन्तरं सुसितैर्गन्धकुसुमैः पात्रैरूपमयैस्तथा दलानाम् अग्रे दलेषु अष्टदलेषु कर्णिकासु और तस्केसरेषु और दलाग्रेषु तत्र दिशानाथानन्तरं अनन्तरं दिशानाथ अष्टग्रह चंद्रमा कुज बुध गुरु शुक्र शनि राहु केतुः एतान् अष्टग्रहाणां पूजनं विधाय दिशानाथान् इंद्राग्नि यम निरति वरुण वायु सोम ईशान ब्रह्म अनंत एतेषां दिशानाथानां सुसितैः श्वेतगन्धपुष्पैः रूप्यमयै पात्रैः रूप्यमयं पात्रं तत्र रूपमयैः रौप्यपात्रेभ्यः रजतपात्रेभ्यः एतेषां पूजनं क्रियते। शक्तयः फुल्लकुन्दाभाः तारहारविभूषणाः सितमाल्याम्बरालेपा ऋजिताञ्जलयो इता राका कुमुदवती इत्यादयः शक्तयः भगवतः सोमस्य आभिमुख्येन स्थिताः दोर्भ्यां हस्ताभ्याम् अर्थात् फुल्लकुन्दाभाः हारादिभिः विभूषिताः तारहारादिभिः विभूषिताः स्थितमाल्याम्बरालेपा श्वेतवर्णाः ऋजिताञ्जलयो सोमस्य परितः अंजलिं निबध्य स्थिताः इति ध्येयम्। इति सिद्धमनुरुमन्त्री शशिनं मूर्ध्नि चिन्तयन् उत्तमाङ्गे मूर्ध्नि स्थाने चन्द्रमसः इन्धनं कुर्वाणः 300 रात्रौ जपेत् मासान् मृत्युंजयो भवेत्। ये मृत्युंजय योगः 300 यदि सोममन्त्रं जपेत् शशिनं मूर्ध्नि चिन्तयेत् उत्तमाङ्गे शशिं विचिन्त्य सूर्य चन्द्रमसं विचिन्त्य यदि 1 सहस्रवारं 300 जपेत् चेत् तेन मृत्युंजयः भवति अर्थात् मृत्यु तं न बाधते और जीवं तस्य जीवभावः तेन आसाद्यते। आत्मा जजानन वरिष्यति न इधते सो देहस्य तत्र देहाभिमानं वियति मर्त्येन देहेन तादात्म्यं वियति और परमात्मना तादात्म्यं भवति इत्येव मृत्युंजयत्वम्। हृदयाम्भोजसंस्थं तं भावयन् प्रजपेत् मनुं राजैश्वर्यं वत्सरेण प्राप्नुयादप्यकिञ्चन। तो दीर्घायुत्वं दीर्घायुष्य प्रयोगानन्तरम् इदानीं राजैश्वर्य कामनया किं कुर्यात् हृदयकमले सोमं भगवन्तं भावयन् यदि मनुः जप्यते 1 वर्षपर्यन्तं जप्ते सति तस्य राज्यम् ऐश्वर्यं च प्राप्तं भवति। आहाराचारनियतो जपेत् लक्ष्यचतुष्टयम् असंशयतरं तेन निधानादि च लभ्यते। तो आहार आचारादिषु यदि नियमः नियतः सन् चतुर्लक्षपर्यन्तं यदि सोमस्य मनोः जप्यते तो तेन निधानादि क्वचित् ये खनिता निधि और क्वचित् यस्य निखनिता वा निधि निधानं क्वचित् अन्यत्र वा न्यस्तं धनं तेन प्राप्यते। घोरज्वरगरा शीर्षरोगा कृत्याश्च कामलाः तान् तन्मन्त्रयुतजापेन नश्यन्ति सकलापदा। तो अत्र अग गराः विषाः शीर्षरोगाः तृतीया कामला अस्य मन्त्रस्य ये सहस्रजपेन सर्वापि आपदाः नश्यन्ति। नित्यशः प्रजपेत् मन्त्रं पूर्णासु विजितेन्द्रिया।
जपेद मनुम यथा शक्तिम लक्ष्मी सौभाग्य सिद्धये तृतीयं मंडलानां तु कृत्वा पाश्चात्य पौर्विकम तत्र पूर्व पश्चिमायां दिशि और मंडलत्रयं विलिख्य पश्चिमे आसीनाः सन् मध्यसंस्थे तत्र मंडलानां त्रयं तृतीयं लिखेत् एकस्मिन् स्वयंभूपिषेत् एकस्मिन् देवता संस्थापयेत् सोमस्य भगवतः मण्डलं विरचेत और दक्षभागे तत्र तस्मिन् पूजा उपस्करणानि स्थापयेत् पूजा उपस्करणानि संस्थापयेत् पूर्वस्मिन् पङ्कजोपेति पूर्ववत् सोममर्चयेत् पूर्वतः पुरतः यन्मण्डलं वर्तते तस्मिन् पङ्कजोपेतं पूर्ववद्यथा राका कोमलवती इत्यादिभ्यः और भरणी कृत्तिका इत्यादि शक्तीनां शक्तीनां सहैव भगवन्तं चन्द्रं समर्चयेत् संस्थाप्य राजदं तत्र चषकं परिपूरयेत् गव्येन शुद्धपयसा स्पष्टपात्रो जपेत् मुनम् तत्र राजतं चषकं परिपूरयेत् रजतं चषकं जलेन तस्मिन् संस्थाप्य पूजनं कुर्यात् पञ्चगव्येन शुद्धपयसा स्पष्टपात्रो स्पृष्टपात्र पात्रं संस्पृशन् एव मनोः जपं कुर्यात् पूर्वादिक्रमतो मन्त्री नत्यन्ताः पूजयति मम राजैश्वर्ये श्री अर्घ्यदान प्रकारम् अष्टोत्तरशतावृत्त्या दद्यादर्घ्यम् अथेन्दवे विद्यामन्त्रेण मन्त्रज्ञो यथावत् तदगतात्मन विद्ये विद्यापदे प्रोक्ता मालिनी च चंद्रिणी चंद्रमुख्याग्निजायाश निगदेत् प्रणवादिकम् विद्या इत्यस्य अपरः कश्चित् उत्थारः वर्तते विद्यामन्त्रस्य प्रणवबीजादित्वं मूलमन्त्रत्वम् आत्मा प्रणवबीजादित्वं अन्यत्र विद्यामन्त्रस्य विद्यामन्त्र मन्ये अस्ति बीजमन्त्र एव विद्यामन्त्र ओम बीजं स्वाहा शक्तिः और प्रोक्तानि इति अग्निजनने प्रोक्तानि सहस्रार्षिः ये अस्य होम विधानं मितः परं वर्तते होमः होम विधानं कथं स्यात् इत्यत्र वर्तते अष्टोत्तरशतावृत्त्या दद्यादर्घ्यं मथेन्दवे पात्रं करेण स्पृष्ट्वा अष्टोत्तरशतवारं मन्त्रं जप्त्वा तदनन्तरं चन्द्रमसि अर्घ्यं दीयते अर्घ्यं दद्यात् विद्यामन्त्रेण मन्त्रज्ञो यथावत् तद्गतात्मना तत्र विद्यामन्त्रेण विद्ये विद्यापदे प्रोक्ता मालिनी च चन्द्रिणी चन्द्रमुख्याग्निजायाश्च निगदेत् प्रणवादि ओम विद्ये विद्यामालिनी चन्द्रिणी चन्द्रमुखी स्वाहा इत्येव मन्त्रम् अत्र एवमेव अस्य मन्त्रस्य उद्धारः भवति प्रतिमासं षण्मासपर्यन्तं काङ्क्षितां सिद्धिं प्राप्नोति इष्टाय दीयते कन्या कन्यां विन्देति चेष्टां यदि कन्यादानं क्रियते तो योग्यवराय कन्या दीयते और कन्याम् अपि विन्देत् स्वाभीप्सितं वरं प्राप्नोति अनेन अर्घ्यदाय सोम अर्घ्यदानेन अमितां श्रियमाप्नोति कान्तिं पुत्रान् यशः पशून् सोमार्घ्यदाता लभते दीर्घमायुष्य विन्दति
तो अमिताम श्रियम कांतिम पुत्रान यशः पशून सोमार्घ्यदाता एतान सर्वान् प्राप्नोति और दीर्घायुष्ट भवति इति सोम मंत्र विधि प्रणिगदिता संग्रहेण मंत्र विदाम उपकृतये अमित लक्ष्मी मेधायी प्रीति असंपत्ति तो एवं दैहिकम आमुष्मिकम अपि सोम मंत्र अनुष्ठानेन सुलभम भवति अथाविनि मंत्रान् अखिलार्थ सिद्धि प्रदान प्रवक्षे जगतो हिताय सर्प्यादिकृप्तीन अपि सांग भेदान स्तरिष्ट्यादिकृप्तीन ऋषि इत्यादि नाम सह कृप्तीन तर्पणादिकम सांग भेदान सार्चा विशेषान सजपादिकाश्च दियतो दशमोर्घिसर्गयुतो भोसर्गो भृगुलांत षोडशाच्च उत भुगदयिता ध्रुवादिकोऽयम् अनुरुक्तः सुसंवृत्तितः कृशानोः कृशानोः अग्निः कृशानोः अग्निः रजोगुण सतोगुण प्रधानम प्रधानम सूर्यम सतोगुण प्रधानस्य सूर्यस्य विधानम् उक्त्वा रजोगुण प्रधानस्य चन्द्रमसः उक्त विधिं प्रतिपाद्य इदानीं तमोगुण प्रधानस्य अग्नेः कृशानोः मन्त्रविधानम् उच्यते अस्य मन्त्रस्य भृगुः ऋषि गायत्री छन्दः अग्नि देवता और द्विषः ससूक्तै मंत्रैः वाक्यैः स्वशक्तिकपाशान् साङ्कुशवरदाभयान् दधत् त्रिमुखा मुकुटादिविदुषो अवतात चिरं पावक प्रसन्नो न मंत्रस्य उद्धारः ओम अग्नये स्वाहा ओम अग्नये स्वाहा इति मन्त्रः ओम अग्नये स्वस्ति पूर्णे स्वाहा प्राग प्रोक्तानि अंगानि दिशः समुक्तैश्च मन्त्रवाक्यैर्वा स्वस्ति शक्ति स्वस्तिकपाशान् साङ्कुशवरदाभयान् दधत् दधत् त्रिमुखः अग्निर्ध्यानं किम् अत्र त्रिमुखः अंकुशवर भय शक्ति स्वस्तिक पाश इत्यादि तत्र भविष्यति कति भवन्ति अग्नेः एक द्वि त्रि चतुः पंच षट् सप्त अष्ट अष्ट अष्टभुजा और त्रीणि मुखानि मुकुटादि विविध भूषो अवतात चिरं पावक प्रसन्नो वह जपेदिमम् अनुमृतं ऋतुरक्षापादरात् ऋतुरक्षं षडलक्षम् आदरात् जपेत् दशांशतः प्रतिजुह्यात् पयोन्धसा तो जल अनेन पयोन्धसा क्षीर इत्यादीनां पय पायसान्नेन पायसा पयसा तद्दशांशं जुहुयात् सर्पिषा ससर्पिषाप्यसित तरैश्च साष्टिकैः ससर्पिषा सर्पिषा अर्थात घृतेन और साष्टिक धान्येन सिततरैश्च असिततरैश्च साष्टिकैः असिततरः श्वेतवर्ण श्वेत कृष्ण इतरः अर्थात शुक्ल वर्णैः साष्टिक धान्येन साठी इति देशभाषायां तैः अर्चयेत् विधिवत् विभावसुम् पीता श्वेतारुणा कृष्णा धूमा तीव्रा स्फुलिंगिनी रुचिराज्वालिनी चेती कृशानोर्नवशक्तयः पीता श्वेता अरुणा कृष्णा धूम्रा तीव्रा
स्फुलिंगिरी रुचिरा ज्वलिनी कृशानोः अग्नेः नवशक्तयः सन्ति। पीठे तनूनपातः प्रागङ्गैरष्टमूर्तिभिस्तदनु भूयश्च शतमखाद्यैर्विधिनाथ हिरण्यरेतसं प्रयोजयेत्। पीठे तनूनपातः प्रागङ्गैरष्टमूर्तिभिः भूयश्च शतमखाद्यैः विधिना शतमखादिविधिना अत्र हिरण्यरेतसं प्रयुज्येत। मूलेनैव तत्र अष्टमूर्तिभिः भूयश्च शतमखाद्यैः शतमख इन्द्रादिभिः तदिन्द्राग्नियमनिरति यद्वा इन्द्र इति क्वचित् इन्द्राय वोषट् इति विश्वे देवा षष्टिकृत होमः होमेऽपि इन्द्रः भवति। तत्र मन्ये आगमिकत्वात् शतमखा शतमखाद्ये शतमख तत्र इन्द्राग्नियमनिरति वरुण इत्यादीनां दशदिक्पालानामेव अत्र प्रसंगः विधि प्रतीयते। विधिनाथ विरण्यरेतसं प्रयजेत। आज्यैरष्टोर्ध्वशतं प्रतिपदमारभ्य मंत्रविद दिनशः चतुर्मासान् जुह्यात् लक्ष्मी अति लक्ष्मीरत्यायता भवेत्। यः चतुर्मासपर्यन्तं प्रतिपत्तिथिम् आरभ्य अष्टोत्तरशतवारं अग्निदेवताम् उद्दिश्य होमं कुर्यात् तेन अत्यायत्ता तस्मै लक्ष्मी अतीव तत्र बहु विपुलं धनं प्राप्यते। वृद्धाभिशालीभिर्दिनमनुजुह्या तथा अब्दमात्रेण एक वर्ष पर्यन्तं यदि शुद्धशालीभिः प्रतिदिनं होमं कुर्यात् शालिगृहं स्यात् गोमय हिष्याद्येष्ट संकुलं तस्य शालिग्रहं यत्र अन्नादीनि संभरन्ति जनाः भण्डागारः तत्र सर्वं परिपूर्णं भवति। शालिग्रहं स्यात् गो महिष्यादैः गावः महिष्ये इत्यादिभिः तस्य संकुलं सदैव परिपूर्णं भवति। शुद्धानैर्घृतसिक्तैः प्रतिदिनमग्नौ समिधैः जुह्यात् अन्न समृद्धिरमहती स्यादस्य निकेतने अवधमात्रे। तो तद्वत् अन्नस्य निकेतने अब्दमात्रेण एक वर्षपर्यन्तं यदि अग्निं समिद्धादनौ शुद्धानेन घृतादिभिः सिक्तेन यदि प्रतिदिनं होमं कुर्यात् तस्य गृहे महती समृद्धिः तिलैः सुशुद्धैः षण्मासात् जायते महालक्ष्मी। कोदैः सकलहारैरपि जातिकुसुमैश्च जायते सिद्धिः। पालाशैः पुनरिधमुखैः सरसिजैर्बिलवैः शरत्कोत्पलैः दुग्धैर्वीरुहसम्भवैः खदिरजैर्व्याघ्यातवृक्षोद्भवैः दूर्वाक्यैः समीपिकङ्कतभवैः अष्टोर्ध्वयुक्तं शतं नित्यं वा जुह्यात् प्रतिपदं मन्त्री महासिद्धेभ्यः द्रव्येभ्यः यदि प्रतिपदं प्रतिदिनं यदि प्रतिपदायां एभ्यः यदि होमादिकं कुर्यात् समन्त्री महती सिद्धिं प्राप्त। आरभ्य हृतयेग्ने जातवेद इहावः सर्वकर्माणि चेत्युक्त्वा साधयाग्निव धूर्मनु दृष्ट्या अस्य द्वितीयं मन्त्रं वर्तते तारव्याहृतयश्चाग्ने। ओम स्वतन्त्रं व्याहृतिः तदनन्तरं जातवेद ओम भूर्भुवः अग्ने जातवेद इहावः सर्वकर्माणि साधय स्वाहा। द्वितीयं
अस्य ऋषिः पूर्वोक्ता अर्थात् अस्य मंत्रोंगानि वर्णभिन्नेन अस्य कः वर्तते ऋषिः कः आसीत् अत्रि ऋषिः अत्रि ऋषिः पंक्तिश्चन्दः न ये भृगु ऋषि अस्य भृगु ऋषि गायत्री छन्दः अग्निर्देवता और अनेन अग्नि जातवेद यः वः लोहिताक्ष सर्वकर्माणि साधय साधय इत्यादि मंत्रेभ्यः ये क्रियते किं नाम अस्य अंगादिन्यासः पूर्ववद् ऋतुभूतादिशास्त्री दिशा त्रिकरणयुगलार्णैः दिशा त्रिकरण युगलारणैः मूलमनुना अथ कुर्यादङ्गानि क्रमशः एव मन्त्रित्तमः पूर्ववद् ऋतु भूत ऋष ऋतु कति षड् ऋतुः पंचमहाभूतानि दिशा दश दिशा त्रि करणयुगलारणैः अत्र ये अस्य जो लोहिताक्ष इह वह यद्वा व्याहरिति इत्यादिकं प्रणव व्याहरिति अग्ने जातवेदस अनेन मंत्रेण षडङ्गन्यासादिकं कुर्यात् एवाश्वत्थसुरद्रुमो दरुः निर्यान्तमश्वाकृतिं वर्षन्तं धनधान्यरत्ननिचयान् रन्ध्रैः स्वदैः सन्ततं फलाप्लुतस्वरोम विवरम् अक्तार्तिसम्भेदनं वन्दे धर्मसुखार्थमोक्षफलदं दिव्याकृतिं पावकम् एवं पावकस्य एवं विधं पावकम् अग्निदैवतं ध्यायमानः यदि येभ्यः मूलमन्त्रेण अङ्गन्यासादिकं विधाय होमादिकं कुर्यात् चेत् तस्य चतुर्विध धर्म सुखार्थ मोक्ष फलम धर्मः सुखम कामः अर्थः मोक्षः सर्वं तेन अधिगम्यते जप्याच लक्ष्यमानं मंत्री संदीक्षितो तमनुमेनं जुहुयाच तदवसाने गदसिक्तैः पायसैर्दशांशेन तेनं मनुम् अग्निं जातवेदस उपरि यस्य उद्धारः अस्माभिः कृतं जुह्या तदवसाने गतसिक्तैः पायसैर्दशांशेन एकलक्षपर्यन्तं जपं कुर्यात् एकलक्षमानं जपं कुर्यात् तस्य दशांशं तस्य होमं कुर्यात् और अंगैर्हुतवः मूर्तिभिर आशेषैः संयजे तदस्रैश्च एवं हुतवा मूर्तिं भगवन्तम् अग्निं एभ्यः यजनादिभिः परितुष्य पावकम् इति मन्त्रितमो गन्धाद्यैर् अनुदिनं तमुपहारैः दिनावतारे मनुमेन मन्वहं जपेत दिनावतारे श्वः भूते कल्या एनं मनुम् एकसहस्रं नियमपूर्वकम् अग्नेः मनुं जपेत अधृश्यतायै यशसे श्रियै रुजां विमुक्तये युक्तमतिस्तथा आयुषे तो अस्य अग्निवत् अनाधृष्ट्यं देवानाम् अधृष्ट्यः भवति केनापि दर्शयितुं न शक्यते अग्नितेजस्वी यशसे कीर्तिर्भवति श्री च प्राप्नोति श्रियं प्राप्नोति रोगमुक्तः भवति आरोग्यं भवति एवं युक्तमतिस्तथा आयुषे दीर्घायुष् भवति शाली तण्डुलकैः सितैष्टपयसा हुत्वा हविः पावकं गन्धाद्यैः परिपूज्यतेन अभिषा संवर्त्य पिण्डं महत् आज्यालोडितमेकमेव जुहुयात् जप्त्वा मनुं मन्त्रवित् साष्टोर्ध्वं प्रतिपद्यतो शतमतः यादिन्दिरावत् एक वर्षपर्यन्तं शाली तण्डुल श्वेतपयसा पावकं पावके यदि होमं कुर्यात् गन्धादिभिः पीठं परिपूज्य पिंडम संवर्त्य आज्यालोडितम् एकेनैव आलोडितेन एक जुहुयात् एकेन आलोडितम् आज्यम् अपि यदि मंत्रं जप्त्वा यदि जुहुयात् साष्टोर्ध्वम् अष्टात् अधिकं प्रतिपद्यतो शतमतः अर्थात 100 अष्टोत्तर शतम यदि प्रत्यहं
प्रातः काले उत्थाय जपं कुर्यात् होमादिकं कुर्यात् स्यादिन्दिरा वत्सरात् एकवर्षेणैव तस्य गृहे लक्ष्मी निवसति। श्रीसूक्ते वर्तते तां मावः जातवेदो लक्ष्मीमनवगामिनी। मंत्री प्रतिपतिपदं जुहुयात् पयोन्नयि साज्यैर्भवेन्न खलु तत्र विचारणीयम् संवत्सरा सचनिकेतनमिन्दिराय अष्टोत्तरशतं मृगमुद्रयेव। मंत्री प्रतिपदं मृगमुद्रा मृगी मुद्रया एवं मृगी मुद्रया यदि मंत्री प्रतिपदं जुहुयात् पयसा अन्न अन्न पयसान्नेन साज्यैर्भवेत् न खलु तत्र विचारणीयम्। तत्र साज्यैः आज्यादिभिः युक्तं स्यात् तत्र विचारणीयं न भवति। न आज्यं तु सदैव स्यादेव तावत्। संवत्सरासनिकेतनमिन्दिराय एक संवत्सरपर्यन्तम् एवं कुर्वाणः लक्ष्म्याः निवासः भवति। लक्ष्मी निवासः जायते अधृष्ट्यतायै। अत्र प्रयोगे प्रयोगे अधृष्टताये नृसिंहबीजयोगं यशसे जपायोगं श्रिये तद्योगं रुजां विमुक्तये दुर्गायोगं मृत्युंजययोगं च आह। शत्रुभ्यः धर्षणं न इच्छति अधृष्यं तो नृसिंहबीजस्य योगं कुर्यात्। नृसिंहबीजक्षरम् इति बीजं प्रयुज्य अनेन अग्ने जातवेदसे उतावः इत्यादि मंत्रेण होमं कुर्यात्। लोहिताक्ष न लोहिताक्ष तो न वर्तते लोहिताक्षग्रेवन् तत्र उद्दीपनाय प्रयुज्यते। रुजां विमुक्तये नृसिंह यशसे जपायोगं श्रिये यशसे श्रीबीजयुक्तम् अग्निमन्त्रं जपेत्। रुजां विमुक्तये दुर्गायोगम आयुषे दुर्गायोगम भवति रोगमुक्त्यर्थम और आयुषे दीर्घायुत्वं भवति दीर्घायुत्वं भवति मृत्युंजय योगेन। तत्र मृत्युंजय योगेन जुंसा इत्यस्यैव योगः भवति। युक्तम् अतिरिति तद्बीजो बीजोदित ध्यानमाह जप्त्वा मंत्रम मंत्र विधि श्रीयोगम देहि में इत्यत साध्य योगम च आह। कौशेषां मंत्राणाम जपत दुर्गा और नृसिंह नृसिंह मृत्युंजय इत्यादीनां योगा कथं भवति तत् अस्त केवलं दिङ्मात्रम् अत्र प्रदत्तम्। अष्टोर्ध्वं शतं हविषा मन्त्रेण नेन नित्यशो जुह्यात् षण्मासादाढ्यतमो भवति नरो नात्र संदेह। काले वे शुद्धा भी प्रतिदिनम अष्टोत्तरम शतम जुह्यात् धन धान्य समृद्धस्यान्मन्त्री संवत्सरार्धमात्रे। षण्मासाभ्यन्तरे यदि शुद्धेन शुद्धाभिः शालीभिः अष्टोत्तरशत होमं कुर्यात् चेत् एक संवत्सरार्धमात्रे षण्मासान् अभ्यन्तर एव जनः अतीव समृद्धः जायते। धनाढ्यः और धान्याढ्यः भवति। आज्यैरहितं जुह्यात् प्रतिमासं प्रतिपदं समारभ्य अतिमहती लक्ष्मी स्यात् तस्य तु षण्मासतो न संदेह। अरुणैः पुनरुत्पलैः शतं यो यः अरुणवर्णैः रक्तोत्पलैः मधुराक्तैः एकशतवारं प्रतिदिनम् एक अर्ध संवत्सर षण्मास पर्यन्तं होमं करोति तो मनुना अपि अमुना शताधिकं सप्रलभेद मंक्षो महत्तरां च लक्ष्मी। जाति पलाश करवीर जवाख्य बिलव व्याघात केसर कुरंड भवै प्रसूने एकैकशः शतमथो मधुरत्रयाक्तेर्जुह्वन् प्रतिपदं श्रियमेति वर्ष। एक वर्षेण एभ्यः जाति पलाश इत्यादिभिः जुह्वन् प्रतिदिनम् एवं जुह्वन् एक वर्षाभ्यन्तरे सतु आढ्यः जायते। खण्डैश्च सप्तदिनमप्यमृतालतोत्थैः अमृता नाम कश्चित् वल्लरी भवति तस्य खण्डैः यदि हुनेत अमरबेल इति भवति तस्य न भवति मूलं न भवति। कथं रामचन्द्र महाभाग
अमृतालता। एवं एवम् आचार्य भवती सा कदापि न म्रियते सदैव शुष्कापि पुनरुज्जीवति जल प्राप्ते जले सति। तस्य खण्डैः यदि पुनर्गुणसहस्रमथोपयुक्ते त्रिसहस्रपयोक्तैः पयसा अभ्यक्तैः अमृतालता लता लतोत्थैः खण्डैः यदि हुनेत् तर्हि सम्यक् समर्ज्य दहनं त्वचिरेण जन्तुः चातुर्धिकादिविषमज्वरतो वियुन्। तो सम्यक् दहनम् अग्निदैवतं समभ्यर्ज्य यदि होमं कुर्यात् अचिरेण चातुर्थिकादि विषमज्वरः नश्यते। अर्थात यन्निमित्तम् एवं विधा प्रयोगः क्रियते स ज्वरात् विनिर्मुक्तः स ज्वरात् विमुच्यते। क्षीरद्रुमत्वगभिपक्वजलैर्यथावत् सम्पूर्य कुम्भमभिपूज्य कृशानुमत्र जप्त्वा मनुं पुनरमम् अमुं त्रिसहस्रमात्रं सैकक्रिया ज्वरहरि गृहवैकृतगनि गृहकृत गृहेभ्यः यत्किमपि विकृतं तस्य मारणाय तस्य प्रशमनाय सेकः अभिषेकक्रिया भवति। तस्मिन् क्षीरद्रुम इत्यादिभिः क्षीरद्रुमस्य त्वग् इत्यस्य क्वाथं निर्माय तेन क्वाथ जलेन विधिवत् यथावत् कुम्भं सम्पूर्य कुम्भस्य अर्चनादिकं कृत्वा तस्मिन् कृशानुम् अभिपूज्य अग्निम् अभिपूज्य एनं मन्त्रं जप्त्वा यदि त्रिसहस्रमात्रं मनुं जपेति चेत् तस्य अभिषेकेन ग्रहबाधा और ज्वरबाधा च नश्यते। वयसि हृदयदगने भानुमालोक्य तिष्ठन् प्रजपतु च सहस्रां नित्यशो मन्त्रमेनं सदुरितमपमृत्युं रोगजातं च हित्वा व्रजति नियत सौख्यं वत्सरात् दीर्घमायुः। भानुम् आलोक्य भानुसूर्ये त्राटकादिकं कुर्वन् हृदयदगने जले यदि समुद्रे नदे स्वरनिम्नगायां वा एवं हृदयदग्ने जले निमज्य सूर्यं ध्यायमानः यदि एकसहस्रमन्त्रं प्रतिदिनं जपेत् चेत् तस्य पाप्मा नश्यन्ति, रोगाः प्रणश्यन्ति, नियतसौख्यं स तु नियतसौख्यं परमानन्दं प्राप्नोति एकवत्सरायण और दीर्घायुष्य भवति। मनुना मुनाष्टशतसप्तमथ प्रप्येज्जलं ज्वलनदीपनकृत् गुरुभुक्तुदरगं तमुना परिजापितं पचति कुक्ष्यनलः। तो यद्यपि गरिष्ठम् अपि भुक्ते सति यदि कश्चित् दाहः भवति पाचनादिक्रियायां पाचनक्रिया सम्यक् न भवति तर्हि एनम् अग्निमनुं सम्यक् जप्त्वा अष्टोत्तरशतजपं जपेन अभिमन्त्र्य तज्जलं पिबेत् ज्वलनदीपनकृत् गुरुभुक्तमप्युदरगं तमुना परिजपितं पचति। यदि गरिष्ठम् अन्नम् अपि भुक्तं किं न स्यात् तो अनेन मन्त्रेण अभिमन्त्रितं जलं पीत्वा तस्य सम्यक् कुक्ष्यनलः अर्थात् जठराग्निः तम् अन्नं सम्यक् पचति। पुनेदरुणपङ्कजैः श्रीमधुराप्लुतैर्नित्यशः सहस्रमृदुमासतः पृथुतरा रमा जायते। अरुणकमलैः त्रिमधुराक्तैः गुड़ शर्करा और मधु एभ्यः परिप्लुतं यदि प्रतिदिनं होमं कुर्यात् एकसहस्रमृतमासतः एकसहस्रवारं प्रतिदिनं हुनेत् चेत् तर्हि ऋतुमासदर्शनमासाभ्यन्तरे ऋतुतरा रमा जायते। तस्य तेन बहुश्री प्राप्यते। प्रतिपतिपदं हुनेदिति बुधोऽथवा संवत्सरं विनष्टवसुरप्यसौ भवति चेन्दिरा मन्दिरम्। प्रतिपदं यदि बुधवासरे वा बुधो अथवा संवत्सरं हुनेदिति बुध अत्र विद्वान् इत्यस्य पर्यायः। यद्वा बुधोऽथवा बुधवासरे वा और प्रतिपदं वा यदि एक संवत्सर पर्यन्तं होमं कुर्यात् स विनष्टवसु यद्यपि तस्य धनं नष्टमपि धनं तेन पुनः प्राप्यते विनष्टवसुरप्यसौ भवति चेन्दिरा मंदिरम। विनष्टवसु अर्थात ये कंगाल इत्यादि
केमद्रुम योगः अपि किं न स्यात् एकवर्षेणैव ततु इन्दिरायाः मन्दिरं मत्तात् यथावत् आख्याः जायते इति प्रपञ्चसारविवरणे पञ्चमः पटलः। इदानीं महागणेशस्य मनो वर्तते षष्ठे। अथ संग्रहेण कथयामि मनुमपि महागणेशितुः यं समवहितधियः सुधियः समुपास्य सिद्धिमधिकां प्रपेदिरे। गणेशस्य भगवतः मनुः इदानीम् उच्यते यम् अवहितधियः सुधियः समुपास्य सिद्धिमधिकां प्रपेदिरे। तत्र सिद्ध्यादीनि यः यं गणेशबीजम् आराध्य अद्यावधिकाः ये गणेशबीजम् आराध्य ये सर्वे विसिद्धाः महतीं श्रीं प्राप्तवन्तः। तारश्री शक्तिमारा वने गणपति बीजानि दण्डीनि चुक्त्वा पश्चाद्विगणं चतुर्भ्या वरवरनमथो सर्वयुक्तं जनं च सर्वयुक्तं जनं च आभाष्य मेन्तं वशमिति च तथैव आनयेति दृष्टान्तः प्रोक्तोऽयं गाणपत्यो मनुरखिल विभूतिप्रदः कल्पशाखी। ये कल्पशाखी कल्पवृक्षस्य शाखासदृशोऽयं मनुः अतीव अस्य बहु महात्म्यं वर्तते। तस्य उद्धारः अपि कूटाक्षरैः एव कृतं। कथं मन्त्री विघ्नेश्वरस्य समृद्धिमन्त्रानन्तरं महासमृद्धिद्विदस्य विधानं वक्तुम् आरभ्य। समृद्धिः लौकिकी समृद्धिः भवति स्वपादमूलसेविनाम् अपार वैभवप्रदं। तत्र गणपति पुत्रे वर्तते तो स्वपाद अपार वैभवप्रदानाम् एतावता सूर्य चंद्र अग्नि और सोम इति मंत्राणां विधानं प्रोक्तं, किन्तु ते वैभवप्रदायिनः सन्ति। अपार वैभवप्रदं महत् समृद्धिदाता भवति गणेशमन्त्रः। तस्य उल्लेखः इदानीं क्रियते। तस्य श्वः अस्य विचारः श्वः भविष्यति। इदानीं किञ्चित् षोडशीकारणवः अवलोक्यते। यः इन्द्रियाणाम् इन्द्रियगोचराम् अनिन्द्रियगोचरा मोहीमपि स्थितिं न जानन्ति इत्यर्थः। यादृग् उतत्वः पश्यन् इत्यादि तत्र ऋग्वेद ऋचातृदारिता उतत्वः पश्यन् न शृणोन् उतत्वः पश्यन् न ददर्श वाचम् उततः शृण्वन् न शृणोत्येनम् उतो तस्मै तनवग्मुं विसस्रे जाये उपत्ये उषधि सुवासात्। अत्र श्लोके अस्या भूयसी व्याख्या समुचिता। अस्मिन् श्लोके स्वरूपारूप भावना, स्वरूप भावना अरूप भावना, स्वरूप भावनां केषां कृते उतो तस्मै तन्वं विसस्रे। ये वाचं जानन्ति ते ये वाग्देवतया उपकृता तेभ्यः तेषां स्वरूप भावना। ये साधारणाः सन्ति उतत्वः पश्यन् ददर्शमन्ये उतत्वः शृण्वन् न शृणोत्येनां ये साधारणाः अर्थात ये वाग्देवतया अननुगृहीता तेषाम् अरूपभावना। अत्र श्लोके अस्या भूयसी व्याख्या समुचिता। गन्धविस्तरभीत्या प्रस्तुतपदार्थव्युत्पत्त्यनुपयोगात् महतरस्य प्रकटनभीत्या चोपरम्यते। तो ये अस्य श्लोकस्य अत्र श्लोके अस्या भूयति अस्य उतत्वः पश्यन् इत्यादि मंत्राणां प्रसंगे मंत्राणां संदर्भे अस्य श्लोकस्य महती व्याख्या महद्विस्तरः संभवति, किन्तु तत्र गन्धविस्तरभीत्या अस्माभिः उपरम्यते इति ऋजुविमर्शिनीकारः। महामहेश्वराणाम् अन्तर्मुखानां महायोगिनां इयं द्वादशश्लोकी महानिधानम् इत्यवबोद्धव्यम्। ये महामहेश्वराणाम् अंतर्मुखतया ये आत्मनः
सर्वं मम इवं विभा इत्येवं परमार्थतः सर्वविकल्पानां प्रसरे विमहेशता। ये अंतर्मुखाः बहिर्मुखा वा सन्तः विकल्पानां प्रसरे वा अन्तर्मुखतया वस्थिता वा ते महामाहेश्वराणां येषां प्रपञ्चप्रसरे प्रपञ्चविसरे येषां माहेश्वर्यम् अर्थात् परमेश्वरस्य अनुरूपम् ऐश्वर्यं येषां न व्यभिचरति। एतेषां महायोगिनाम् इयं द्वादश श्लोकी गणेश ग्रह नक्षत्र योगिनी राशि रूपिणी इत्यादि आरभ्य और स्तुति अस्य सम्पूर्णं द्वादश श्लोकानां महानिधानं तत्र एतेषां शेवधी वर्तते इत्यवोक्तव्यम्। अत्र व्याख्याने बहुस्मृति संवादः प्रदर्श्यते कर्तुः सम्मतं तद्वक्ष्यति स च सर्वदेवमयम् इति आगमश्च द्विविधः त्रैवर्णिकविषयः सर्ववर्णिकविषयश्चेति। अत्र कर्तृक्येष्विति संवादः। आगमः द्विप्रकार त्रैवर्णिकविषयः भवति श्रुति प्रामाण्य स्वीकुर्वताम् आगमः यत्र ये अस्माकं प्रोक्तं तत् यद् या भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा प्रक्रिया ज्ञेया साध्वी सा च अवस्थिता। किन्तु तत्र सुरेश्वराचार्यवर्याः कथयन्ति किन्तु श्रुति अविरोधेनैव इति शतशः उद्घोषितम् अस्माभिः। श्रुतिविरोधः तत्र श्रुति आनुकूल्य विवेक्षावतां भवति त्रैवर्णिकविषयः आगमः। और ये श्रुति तत्र जात्यादिनैरपेक्षेण और ये वामादीनां उपसव्य मार्गे तत्र सर्ववर्ण विषयः। तत्रापि ब्राह्मणानाम् एकान्ततः आगमशास्त्रं श्रुति प्रामाण्यम् उपेक्ष्य केवलं कौलिकागमेषु ब्राह्मणानां कृते प्रवृत्तिः निषिध्यते। अत्र कर्तृक्ये श्रुति संवादः। वेदागमरहस्यागमयो कर्तृक्यं तो वेदस्य कर्ता आगमस्य कर्ता रहस्यागमानां कर्ता एक एव इति नात्र विवादः। परमेश्वरः कालेन अधिकारार्थित्वादिषु महद्वैकल्यम् उत्पत्स्यति महद्वैकल्यं भविष्यति अत एव वैदिकेषु यज्ञयागादिषु कस्यापि अधिकारः नावशिष्यति इति कृत्वा परमकारुणिकेन भगवता परमेश्वरेण सार्वजनीनानाम् उद्धाराय सुलभतया सुकरतया अनुष्ठेयत्वात् आगमशास्त्रं प्रणीतम्। आगमरहस्यागमयो कर्तृक्यं तु तत्र आगमानां कर्ता कश्चित् अन्यः वेदानां कर्ता कश्चित् अन्यः इति एभ्यः न स्वीक्रियते। द्वादश श्लोकी महानिधानं ये द्वादश श्लोकी गणेश ग्रह नक्षत्र योगिनी राशि रूपी इति स्तोत्र अस्य महत् बहुमहात्म्यं वर्तते। अत्र व्याख्याने अस्य एभ्यः पुष्पाञ्जलिः दीयते। क्वचित् एवं त्रैलोक्यमोहनकवचस्य फलश्रुत्याम् इति 12 श्लोकैः स्तवनं तव तथ्यतः अस्य महात्म्यम् अग्रे वक्ष्यति। अस्मिन्नेव श्लोके इति 12 श्लोकैः स्तवनं तव तथ्यतः भूमौ स्खलितपादानां भूमिरेवावलम्बनम् इत्यादिभिः स्तवनं तव तथ्यतः यथा तथं पारमार्थिकं रहस्य उल्लेखपूर्वकं यत् स्तवनं भवति तद् अनया एव 12 श्लोक्या भवति। अत्र व्याख्याने बहुश्रुतिसंवादः प्रदर्श्यते कर्तुः सम्मतं तद्वक्ष्यति च सर्ववेदमयम् आगमश्च द्विविधः। वेदागम रहस्यागमयो कर्ता ऐक्यं रहस्य गुरुभिः प्रकाशितम्। अनेनपि ईश्वरैक्यं तत्र साधितं माहेश्वरा किम् अस्ति स्वोपज्ञ टीकाकारेण महेश्वरानन्दनाथेन। एतेषां सर्वेषां कर्ता ईश्वरः एक एव भिन्नः वा
तत्र एकैव उक्ते सति तेन येषां कर्तृत्वम् अपि तत्र प्रतिपाद्यम् अपि एक एव इति तत्र स्थापितम्। वन्देतामहमक्षय्याम्। अच्छा, वेदागम विरुद्धाय वेदागम विदायिने वेदागम सतत्वाय गुह्याय स्वामिने नमः। शिवस्तोत्रे उत्पलदेवाचार्यः कथयति वेदागम विरुद्धाय वेदागम विधायिने। वेदागम विरुद्धाय तत्र श्रुति प्रमाणवराकस्य काः उपयोगः आवश्यकता वा इत्यपि लिख्यते। वेदागम विरुद्धाय वेदागम विरुद्धः इति ये अस्य सख्यहानमनैव इष्यते। तत्र भगवता पुरा ब्रह्मणा एकः शिरः तत्र नखरेण लुलितः भगवतः शिवेन ब्रह्मणः शिरः, अत एव वेदागमविरोधः। वेदागमविधायिने तेन वेदागमस्य विरोधः। तत्र वेदागमविरोधः इति युक्ते वेदागमः शिव तत्व प्रतिपादन पराङ्मुखः अंशः वेदात् विरोधितं विरुद्धं तत्र विरुद्धं। वेदागम विधायन शैवपराः ज्ञानकाण्डप्रामुख्येन वेदागम विधानस्य तत्र उपनिषदाम् एव परमतात्पर्यनिश्चायकत्वात् तत्र वेदागमस्य तस्मिन् पर्यवसेयत्वात् अन्येषां कर्मोपास्ति भागस्य तस्मिन् परम्परया समर्पकत्वात् वेदागम विधायिने। वेदागम सतत्वाय वेदानाम् आगमानां च सत्तत्वं सारभूतं यत् गुह्यं तस्मै स्वामिने नमः। ये उत्पलदेवाचार्य श्रुति प्रदीयते। श्रीमद्वाजसनीये श्रीवीरे ब्रह्मयामले ऐतरेयाख्य वेदान्ते परमेशेन विस्तरात्। तत्र अस्य टीका तन्त्रालोक इत्यस्मिन् वाजसनीय संहितायां श्रीवीर आगमे प्रफ्रियापदे ऐतरेय उपनिषदे परमेशेन विस्तरात् परमेश्वरेणस्य विस्तारः पुनः विस्तारः कृतो। वन्देतामिति तत्र वन्देतामहमक्षय्याम् अकाराक्षररूपिणी। अहं यकृतदेहाहन्तारूपः सर्वप्राणिषु संवेदनस्वभावः पूर्णाहं परामर्शविच्छेदशून्यः अन्तरभ्युपगमकल्पो अनन्यमुखप्रेक्षित्वलक्षणस्वातन्त्र्यविश्रान्तिरूपः प्रत्यवमर्शोऽहम् इति आचार्य अभिनवगुप्तपादाः। अहं नाम वन्देऽहं वन्देताम् अहमक्षय्याम्। ताम वन्दे ताम अत्र अन्यत्र उच्यते भगवता अने माहेश्वर अभिनवगुप्तेन अन्यत्र प्रोक्तं वन्दे ताम ताम नाम देवीं। तस्मात् परा एव वाग्देवी इति पदेन निर्दिश्य परावाची शब्दार्थयोः इदन्ताहन्तयोः तत्र भेदः न प्रस्फुट्यते। तत्र अहम् अक्षय्यां तत्र अहम् इति प्रतियोगिनः इदमः तत्र अभावात् तो ये अहम् ये वन्दनादि क्रियायाः कर्ता अहमर्थः कः तत्र उच्यते न्यकृतदेहाहन्तारूपः देहाभिमानगलितः सर्वप्राणिषु संवेदन स्वभावः सर्वेभ्यः प्राणिभ्यः परैरप्युपलक्षयेत्। सर्वप्राणिषु संवेदन स्वभावः पूर्णाहं परामर्श विच्छेदशून्य पूर्णाहं परामर्शे विच्छेदः तत्र अनन्तरित पूर्णाहंता परामर्श सातत्य स्वरसतोपि पूर्णाहंतायाः परामर्शे यत् सातत्यं तादृशः अर्थात परामर्शे विच्छेदवर्ज्यः विच्छेदशून्यः अभ्युपगमकल्पो अन्तः अभ्यन्तरे अभ्युपगमकल्पः स्वात्माभेदेन अभ्युपगम एव अन्तरभ्युपगमः तत्कल्पः अनन्यमुखप्रेक्षित्वं। तत् अनन्यमुखप्रेक्षित्वं नाम स्वयं यत् प्रमाणं यत् प्रकाश्यते तस्य कृते तस्य प्रकाशनाय कश्चित् तस्य सिद्ध्यर्थं कश्चित् प्रमाणान्तरः न अपेक्षते। अत्र अनन्यमुखप्रेक्षित्वं प्रमाण पारतन्त्र्य अभावः
प्रमाणपारतन्त्र्याभावात् लक्षणस्वातन्त्र्यविश्रान्तिरूपः। प्रमाण शास्त्र प्रामाण्य पारतन्त्र्यवर्ज्यः स्वातन्त्र्य विश्रान्तिरूपः प्रत्यवमर्शः अहमस्मि इति आचार्याभ्यनो गुप्तपादः ताम अहम अर्थात ताम इत्थं भूतम् अहम पदार्थम अहम ताम देवीं वन्दे वन्देतामिति आचार्याभिनव गुप्तपादः अक्षय्यां प्रतिपाणि प्रत्युच्चारणं वर्षेषु उत्पन्न ध्वंसिषु समस्त वर्षेषु उत्पन्न ध्वंसिषु समस्तवाचका भेदमय स्वरसोदित परनादात्मना सदा भासमानात् अक्षय्यां तामहम् इदानीम् अक्षय्याम् अकाराक्षररूपिणीं देवी कुलकलोल्लास प्रोलसन्तीं परां शिवाम् इत्यादीनि देवीं विशिंशन्ति। देव्याः विशेषणानि सन्ति। अहं न्यकृतदेहान्तः जातम् अन्यच्च समनन्तरसूत्रोदित चतुर्धस्वरेण कामकलाख्येन परिकल्पित सकल निष्कल शरीरमेनां न जानन्ति न देवा अद्यापि यस्य जानन्ति न मनागदेवता इत्यस्य अत्र अर्धरत्नावली इत्यस्य रत्नावलीकारस्य टीका वर्तते। अन्यच्च अच्छा ये प्रकृष्टज्ञान संपन्न देवैरपि यदे यम दुर्वेज्ञिया किमुताल्पजनैः स्वरूपा रूपभावनामिति स्वरूपभावना अत्र अनेन रत्नावलीकारेण स्वरूपारूप स्वरूप इति स्थाने स्वरूप इति पाठः स्वीकृतः। स्वरूप भावना सकलोपास्ति अरूप भावना शक्ति विशेषानुसन्धि तथा च पिंडम कुंडलिनी शक्ति पदम हंसम प्रकीर्तन सह प्रकीर्तितम रूपम बिंदु समाख्यातो रूपातीतम तो निष्कलम अनेन स्वरूप अरूप इति स्थाने स्वरूपारूप इति पाठः स्वीकृतम्। नित्य अच्छा यदि अनित्यः तर्हि केन निमित्तकारेण भविता किं भूता किमुपादाना इति पदोपादाचार्य व्याख्यान अनवलोकनमूला अर्थात येभ्यः पदोपादाचार्य वर्याणां व्याख्यानं नादीतम् अतएव एवं प्रतिपादितम्। अत्र प्रश्नचतुष्टय प्रतिष्ठयम् आराध्यमुखादवगन्तव्यम् अतिरहस्यत्वात् यह नोद्घाटितम् तत्र मनोरमायाम् इति मनोरमायां दृश्यते। अन्यत् च ताम इत्यादि परां शिवमित्यन्त दशमसूत्रेण प्रथमार्धेन दीक्षाक्रमं दर्शयति। अक्षय्यां अकारादि क्षकारान्ता वर्णा संगृह्यन्ते। हम अक्षय्यां तत्र अक्षय्याम् इति तत्र क्षयादिवर्यां सतत किम् अविच्छेद पूर्णाहंता पूर्णाहं परामर्श विच्छेद्य शून्यत्वम् अत्र अक्षय्य इति पदेन स्वीकृतम्। किन्तु अवरेण शिवानन्दनाथेन अकारादिक्षकारान्ता वर्णा संगृह्यन्ते। ते च समष्टिव्यष्टिरूपेण कल्याणगुरुणा विशिष्टदेहाविघाता पाशमोचका भवन्ति इति क्षकारी भूता। तत्र समष्टिव्यष्टिरूपेण कल्याणगुरुणा अभिध्याता पाशमोचका भवन्ति इत्यतः क्षकारः क्षपणात् तत्र तामीकाराक्षरोद्धाराम् और ताम ईका अकार इति तामीकाराक्षरोद्धाराम् सारा परात्परम् इति ते च समष्टिवर्णाः अकारादिक्षकारान्ता अकारः क्षकारे अन्तर्भूता अतएव ते सर्वे क्षकारे क्षकारीभूता। क्षकारे एव तावत् क्षकारोऽपि संवर्तरूपत्वात् पाशच्छेदक तुरीयरूपत्वात् दीक्षाङ्गरूपत्वात् एकः परिगृहीतः। तो तत्र अस्य मन्त्रम् अपि कूटाक्षरं बहु गोपनीयं मन्त्रं वर्तते। रं क्षं रं यूम् इत्यादि तत्र क्षकार
संस्वर क्षकार एव कालाग्निरुद्रस्य बीजमन्त्रं वर्तते। कालाग्निकोटिरुचिरं शतद्वसुत्था वा प्लावनेषु भवति मूर्तौगवृष्टिं श्यामां घनस्तनतटां सकलीकृतां च ध्यायन्त एव जगतां गुरवो भवन्ति। तत्र क्षकारीभूतम्। क्षकारोऽपि संवर्धकरूपात् पाशच्छेदकतुरीयरूपत्वात् दीक्षाङ्गरूपत्वात् एकः परिगृहीत इति विलोमात्मना मूलादि द्वादशान्तम् अभिधाय सर्वे वर्णाः संहारात्मकतया क्षकारात्मकताम् उपगच्छन्ति। संहारेण अकारम् आरभ्य ते सर्वे विपरीतक्रमेण क्षकारे पर्यवसीयन्ते, अस्तं गच्छन्ति सर्वापि वर्णमाला। मूलादि आद्वादशान्तम् अभिधाय सर्ववर्णानां क्षकारात्मता दर्शिता। अत्र एषा अक्षरयोजना आदिक्षान्तात्मना गणेशग्रहनक्षत्र इत्यादि सूत्रसूचिता या मातृका तां व्यष्टिसमष्ट्यात्मना स्थितां व्यष्टिशरीरे अकारादिक्षकारान्तानाम् और समष्टि ब्रह्माण्डे खगाराक्षररूपिणीं वन्दे नमस्करोमि इत्यर्थः। देवीम् इत्युत्तरार्धेन कुलचक्ररूपं मूलदेव्याः प्रतिपादयति। तत्र ये आत्मा जीवितभूतः सारस्वभावो विच्छेदशून्यो अन्तरभ्युपगमकल्पो अनन्यमुखप्रेक्षितत्वस्वातन्त्र्य विश्रान्तिरूपो अहम् इति प्रत्यवमर्शः भवति। आत्मा अहमर्थः अक्षय्यां प्रतिप्राणे प्रत्युच्चारणवर्षेषु उत्पन्नध्वंसिषु समस्तवाचका भेदमय स्वरसोदित परनादात्मना सदा भासमानात् अक्षय्याम्। योऽसौ नादात्मकः शब्दः सर्वप्राणिष्वस्थितः अथ ऊर्ध्वविभागेन निष्क्रियेणावतिष्ठते। एको नादात्मको वर्णः सर्ववर्णाविभागवान् सर्ववर्ण अविभागवान् सो अनस्तमितरूपत्वात् अनाहत इहोत्ते। तो अनाहतम् इति तन्त्रालोके अनाहत ध्वनिः एवं परिभाष्यते। असौ नादात्मकः शब्दः सर्वप्राणिषु अवस्थितः अध ऊर्ध्वविभागेन ऊर्ध्वकुण्डली अधः कुण्डली इति विभागेन निष्क्रियेण अवतिष्ठते। एकः तेषु नादात्मको वर्णः सर्ववर्ण अविभागवत्। सर्वेषु वर्णेषु आदिक्षान्तमात्रकाक्षरेषु नादात्मना नादसूत्रेण सर्वाणि मात्राक्षराणि तस्मिन् एव एके नादात्मने वर्णे एक वर्णे सर्वेपि अनुस्यूताः सन्ति। सुवनस्तमितरूपत्वादनाहत इहोदितः। तो तत्र अनस्तमितः तस्य अनाहतः आहतः नाम तस्य अवसानं न भवति। सदि अवसाने तस्य पुनः उत्पत्तिरेव न भवति। अतएव स्वरसतोपि अनवरत नदमानत्वात् तस्य नाम अनाहत। अकराक्षररूपिणीं क्रोडीकृतानन्दाद्य कृत्रिमाहं परामर्श प्रथमकलानुत्तराकुलाक्षररूपिणी प्रतिष्ठ अकारो वै सर्वा वाक् यथा शङ्कुना पर्णानि सन्तृण्णानि एवं मकारेण सर्वा वाक् सन्तृण्णानि एवं श्रुतिः वर्तते। गीतायाम् अक्षराणाम् अकारोऽस्मि इति अकारः सर्ववर्णाढ्यः प्रकाश परमशिवः इति इत्यपि अभियुक्तवचनं दानां वचनं वर्तते। तो तादृशीं ईदृशीं वन्दे ताम् इत्यादि वन्दे प्रविभावं करो तां प्रकृताम् अक्षय्य इति क्षयरहित क्षकाराक्षररूपिणीम् इत्यस्य अर्थः। अन्यत् च मूलविद्यादि आद्यबीजगर्भाक्षरमहिमानं वर्णयति देवीम् इति। कुलं ब्रह्माण्यादि महालक्ष्म्यन्तम् अत्र कुलम् इति पदेन निर्दिश्यते। तत् ब्रह्माण्यादि अस्मदादीनां क्रमे ब्राह्मी अकावर्गस्य माहेश्वरी कवर्गस्य कौमारी चवर्गस्य वैष्णवी टवर्गस्य माहेश्वरी टवर्गस्य वाराही तवर्गस्य ऐन्द्री पवर्गस्य यरलवानां भवति चामुण्डा और हलक्षानां भवति महालक्ष्मी इति एतेषाम् अष्टवर्गाणां कुलं भवति। अन्यत्र क्रमे क्वचित् भेदः वर्तते। तन्त्रालोक अन्यत्र मते तु ब्रह्माणि इत्यादि ब्राह्माणि कगारम् आरभ्य ब्रह्माणि इत्यादीनां कवर्गः ब्रह्माणि परः इति अन्यत्र
पद्धतिषु एवं भेदः वर्तते। कुलकलोल्लोलप्रोल्लसन्तीं कुलं षट्त्रिंशत् तत्त्वमयं जगत् कलयति बहिक्षपति पारम् इत्यतेन परिचिनत्तीति कला मायाशक्तिः। तस्य कुलस्य कल्लोलः कलायाः कल्लोलः कुलस्य कलायाश्च कल्लोलः उल्लोलः प्रागुत् उल्लोलः गतिः तस्य गतिः उल्लोलः प्राग्वत् उल्लोलः तद्रूपेण महाशक्तिपुञ्जात्मना वपुषा प्रोल्लसन्ति। उल्लोलः काले तत्र कालहल्लो हलोल्लोल इत्यस्मिन् कालस्य हल्ला तस्य उल्लोलः स्फारः वा उल्लोलः प्राग् तद्रूपेण महाशक्तिपुञ्जात्मना जगदोपुषा प्रोल्लसन्तीम् इत्यर्थः। संविदेव भगवती स्वान्तः स्थितं जगत् बहिः प्रकाशयति इति दर्शन रहस्य। मुकुरनगरवत् तस्मिन् स्वात्मस्वभित्तो कलयति धरणीम् आशिवान्तं जगत्या। यथाहु रहस्य गुरवः चिदात्मैव हि देवोऽन्तः स्थितामिच्छावशात् बहिः योगीव निरुपादानम् अर्थजातं प्रकाशयति। यथा योगिनः ये अस्माकं दक्षिणामूर्तिसूत्रेऽपि आगच्छति बहिर्वोद्भूतं यथा योगिनः दृश्यं दर्पण दृष्टमाननगरी तुल्यं विश्वं दृढसुमाननगरी तुल्यं निजातत्वम् पश्यन्नात्मनि मायया बहिर्वोद्भूतं यथा निद्रया योगिन यथा निद्रया बीजश्चान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः अस्य अग्रे माया प्राङ्निर्विकल्पो पुनः मायाशक्तिविलासकल्पितमहाव्याहुनः प्राङ्निर्विकल्पं पुनः यथा योगिनः तत्र योगिनः योगिभिः यथा अन्तःस्थितं विश्वं बहिः प्रकाश्यते निरुपादानम् अर्थजातं योगिना यथा घटादिनिर्माणाय तत्र उपादानं भवति किं नाम उपादान मृत्तिका चक्रं कुलाल इत्यादीनाम् आवश्यकता भवति। तद्वद् योगिभिः योगव्याघ्र योगगन्ध इत्यादि निर्माणाय कश्चित् निरुपादानम् एव अर्थजातं योगिभिः प्रकाश्यते। तो तद्वद् चिदात्मैव हि देवोऽन्तः इच्छावशात् बहिः योगीव यथा योगिनः एवं स्वसंकल्पेनैव कायव्यूह निर्माणादि शक्त्या तत् निर्वान्ति एवमेव अर्थजातं अत एव उक्तं प्रोल्लसन्तीं परां शिवम्। रहस्यगुरवः ये रहस्यगुरवः अत्र उत्पलदेवाचार्यः वर्तते ईश्वर प्रतिविज्ञाकारिकायां परां पूर्णां शिवां चिद्भैरवीं भैरवरूपिणीं ताम् अहं वन्दे। ऋजुमर्षिणीकारः अर्धरत्नावल्याम् अस्य वन्दे तां वन्दे प्रविभावं करोमि तां प्रकृतां मक्षय्यां क्षयरहितक्षकाराक्षररूपिणीम् इत्यर्थः। तत्र क्षयरहिताम् क्षकाराक्षररूपिणीम् इति क्षकारः अपि तत्र सर्वेषामेव किं भवति विश्रामभूमित्वात् सर्वेषां वर्णानां क्षकारस्य अपि क्षयः न भवति इत्यभङ्ग्या सूच्यते। अन्यच्च मूलविद्यादि आद्यबीजगर्भाक्षरस्य महिमानं वर्णयति। मूलविद्या आद्यबीजगर्भाक्षरस्य महिमानं कुलं ब्रह्माण्यं मातृका अष्टधा व्यवस्थितं तस्य कला कुलकलोल्लासः कुलं ब्राह्म्यादि मातृकाः तस्य कलाः कुलकला और ताश्च प्रत्येकम् अष्टकव्याप्त्या चतुष्टस्य संख्याकाः अष्टाष्टकं तत् भवति। अष्टाष्टकम् अस्य अत्र बहुविस्तरः वर्तते। तत् भास्कररायस्य किं वर्तते तस्मिन् टीकायां ललितासहस्रनाम टीकायां
महाचतुष्टष्टिकोटि योगिनीगणसंहिता इत्यस्य। तो प्रत्येकम् अष्टकव्याख्या कुलकलायाः अष्टकं ब्राह्म्यादीनाम् अष्टकं, तदनन्तरं ब्राह्म्यादीनाम् अपि एकैकस्य अष्टकं, तदनन्तरं सर्वान् आहत्य अष्टाष्टकं भवति, चतुष्षष्टिसङ्ख्या। आश्रमूलमन्त्रवाच्य मूलदेवतायाः स्वरूपरूपा। मूलमन्त्रवाच्य मूलदेवताय मूलमन्त्रत्वमन्ये पञ्चदशी इत्यस्यैव अत्र सङ्केतः वर्तते। तासां कलानाम् उल्लोलः तरङ्गातिरेकः। सा च मीढ्रादि आद्वादशान्त नवाधारलक्ष्येषु समष्टिव्यष्ट्यात्मकेषु सुनिपुणमतिभिः चिरं लट्। तो तस्य कलानाम् उल्लोलः तरङ्गस्य अतिरेकः कथं ज्ञायते? यः मूलाधारात् कुण्डलिनी मूल तत्र भवति मूलकन्दनाभिहृदय कंठतालु भ्रूमध्य ललाट ब्रह्मरंध्र द्वादशांत इति पर्यन्तं सप्तदशांत पर्यन्तानां सर्वत्र यैः व्यष्टिसमष्टिरूपेण नवलक्षेषु ये कुण्डलिन्याः जागरणादौ सुनिपुणमतयः भवन्ति तेभ्यः लक्ष्यते। अतएव कलानाम् उल्लोलः तरङ्गातिरेकः। ये सिद्धानां महायोगीनां निधानं वर्तते। यथा श्रीमद्भागवतं वर्तते, श्रीमद्भागवतं किं यद्वैष्णवानां धनं, तद्वत् महायोगिनाम् आत्मपरामर्शे स्वात्मा भेदेन परमेश्वरम् अभ्युपगच्छतां ये तेषां योगिनां महायोगिनां निधानं परमधनम् एतत् द्वादशश्लोकी वर्तते। अत एव कालस्य हल्लोलः येन केनापि एवं स्थूलेक्षिकया स्थूलदृष्ट्या अधिगन्तुं न शक्यते। सुनिपुणमतिभिश्चिरं लप्यते। तत्र प्रोल्लसन्ती सा भगवती स्वविमर्शमयी कलाभिः सहजानंद शंभुना समरसी भूता सती संयोगज आनंद पान क्षीवा। क्षीवा क्षुत परीता तनिर्लेखा तन्वी तपन शशि वैश्वानरमयी। तो सहजानंदेन परमेश्वरेण समरसी भूता अखंडैक तत्र अविनाभाव भूता सामरस्यमापन्ना सती तत् संयोगज उभयो शिवयोः संयोगज आनंदपानेन क्षीवा। ताभिस्ताकमानन्दिता इत्यर्थः। परां शिवामिति सांसारिकान् सर्वान् भावान् उपसंहृत्य सच्चिदानन्दलक्षणे स्वमहिमनि महीयते। अतः परा शिव इति उच्यते। परा सर्वोत्कृष्टत्वात् शिवा आनन्दलक्षणम्। कालहल्लो हलोल्लोल कलनानि अत्र वर्तते। कालस्य यः न यत्र कुलकलोल्लास प्रोल्लसन्तीं परां शिवां चिदभैरवीं रूपाम् इति अर्ध कारः इति ऋजुवर्ष्णिकारः अर्धनावलीकारमते तु शिवाम् आनन्दलक्षणी परा उत्कृष्ट सर्वोत्कृष्टत्वात् परा और आनन्दलक्षणत्वात् शिवा। तः अग्रे काल हलोल्लोल इत्यत्र व्याख्यावत् उल्लोलो महोन्मेषः उल्लोल महोन्मेषः वर्गानुक्रम योगेन इति श्वाध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्मा परमार्थावभासि। नारायण प्रदा नाना न नारायण।